नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधी गोचरः मिथ्याबन्ध विधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। अज्ञानलक्षणं विचार्यमाणमस्ति। ह्यः अस्माभिः असंभव दोष प्रदर्शनाय पूर्वपक्षिभिः कृताः अनुमान प्रयोगाः केचन दृष्टाः। अविद्यायां सादित्वमेव वर्तते इति साधयितुं कश्चिद् अनुमान प्रयोगः, तत्र आगमबाधः सत्प्रतिपक्षः उपाधिश्च प्रदर्शितः। तत्पश्चात् अविद्यायां यदि अभाववैलक्षण्यं वर्तते तर्हि भावत्वं भवेदेव, भावत्वं नास्ति चेत् अभावत्वं भवेदेव। यतो हि भावत्व अभावत्वयोः परस्परं विरोधो वर्तते इति प्रश्नः दृष्टः। तस्य समाधानं कीदृशम् आसीदित्युक्ते परस्परविरोधो वर्तते इति त्वया केन अभिप्रायेण उच्यते? परस्परविरहरूपत्वं वर्तते वा, परस्परविरहव्यापकत्वं वर्तते वा, परस्परविरहव्याप्यत्वं वर्तते वा इति विकल्पं कृत्वा भावत्व अभावत्वयोः परस्परविरहरूपत्वम् अपि नास्ति, परस्परविरहव्यापकत्वम् अपि नास्ति इति प्रदर्शितं। परस्परविरहव्यापकत्वम् अस्ति चेदपि एकस्मिन् पदार्थे भावत्वस्य अभावः अभावत्वस्य च अभावः कथम् उपपद्यते इति सदृष्टान्तं निरूपितम्। एतादृश एव विचारः विस्तरेण प्रथममिथ्यात्वे सत्त्वासत्त्वे अधिकृत्य कृतः अस्ति। ततः पश्चात् प्रकारान्तरेण अविद्यायाः अनिवर्त्यत्वम् आक्षिप्तं तथा च असम्भवः आक्षिप्तः। तत्रापि आत्मवत इति दृष्टान्तनिर्देशः आसीत्। तत्र आत्मत्वस्यैव उपाधित्वम् आशङ्कितम्। पश्चात् उपाधेः साध्यव्यापकत्वं नास्ति किल इति एका शङ्का। तस्याः शङ्कायाः समाधानम् एतावत्पर्यन्तं गते पाठे अस्माभिः चिन्तितं वर्तते। अद्य पूर्वपक्षी प्रकारान्तरेण शङ्कां करोति। अज्ञाने ज्ञाननिवर्त्यत्वं नास्ति इति बोधयितुं प्रकारान्तरम् आश्रीयते पूर्वपक्षिणा। सः भागः अद्य अस्माभिः अवलोकनीयो वर्तते। पश्यन्तु, यत् सादि तत् निवर्त्यं, यत्तु अनादि तदनिवर्त्यम् इति पूर्वपक्षिणा चिन्तितम्। यस्य सादित्वं वर्तते तस्य निवर्त्यत्वं वर्तते, यस्य तु अनादित्वं वर्तते तस्य अनिवर्त्यत्वम् एव स्यात्। भवता अज्ञानस्य अनादित्वं स्वीकृतम्, अतः अज्ञानस्य अनिवर्त्यत्वम् एव आगच्छति।
इति प्रकारान्तरेण अनुमानप्रयोगं करोति। अज्ञानम् अनिवर्त्यम् अनादित्वात् आत्मवत् इति अनुमानम्। अज्ञानं पक्षीकृत्य अनिवर्त्यत्वं साध्यते अनादित्वेन हेतुना। दृष्टान्तस्तु आत्मा। आत्मनि अनादित्वं वर्तते, अनिवर्त्यत्वं च वर्तते। अज्ञानेऽपि अनादित्वं श्रुत्या साधितं, तर्हि पक्षे हेतुर्वर्तते, तर्हि साध्येनापि भवितव्यम् इति अभिप्रायेण इदम् अनुमानम्। अज्ञानम् अनिवर्त्यम् अनादित्वात् आत्मवत् इति। समाधानं सरलम्। अयं हेतुः अप्रयोजको वर्तते। अयं हेतुः साध्यं साधयितुं न प्रभवति। तेन किमुक्तम्? यत् सादि तत् निवर्त्यं, यत् अनादि तत् अनिवर्त्यम्। तर्हि पूर्वपक्षिणाम् अभिप्रायः कः इति प्रतीयते? सादित्वं निवर्त्यत्वे प्रयोजकम्, अनादित्वम् अनिवर्त्यत्वे प्रयोजकम् इति विचिन्त्यैव अज्ञानम् अनिवर्त्यम् अनादित्वात् आत्मवत् इति अनुमानप्रयोगः कृतः। किन्तु सादित्वं निवर्त्यत्वे प्रयोजकं न, अनादित्वम् अनिवर्त्यत्वे प्रयोजकं न। कुतः? उभयथापि व्यभिचारः अस्ति। पश्यन्तु, अनादिरपि प्रागभावो निवर्तते। यदि सादित्वम् एव निवर्त्यत्वे प्रयोजकं स्यात्, तर्हि अनादेः प्रागभावस्य कथं निवृत्तिः? अनादिरपि प्रागभावो निवर्त्यते चेत् निवर्त्यत्वे प्रयोजकं सादित्वम् इति नैव वक्तव्यम्। एवमेव सादिरपि ध्वंसः तार्किकमते न निवर्तते। सादिरपि ध्वंसः अनन्तः इति तैरङ्गीकृतम्। तर्हि अनिवर्त्यत्वे अनादित्वं प्रयोजकम् इत्यत्रापि व्यभिचारो जातः। तथा च सादित्वं वा अनादित्वं वा निवर्त्यत्वे वा अनिवर्त्यत्वे वा प्रयोजकं न, तर्हि अनादित्वेन हेतुना अनिवर्त्यत्वं साधयितुं न शक्यते इति समाधानस्य आशयः। तदुपरि एका शङ्का भवितुम् अर्हति। सादित्वं निवर्त्यत्वे प्रयोजकं न, सादिरपि सादित्वं निवर्त्यत्वे प्रयोजकं न, अनादिरपि प्रागभावो निवर्तते खलु इति उक्तं। तर्हि एतद्दोषवारणाय किं क्रियते इत्युक्ते, भावत्वे सति सादित्वम् अनिवर्त्यत्वे प्रयोजकं भवतु, भावत्वविशिष्टसादित्वं निवर्त्यत्वे प्रयोजकम्। अस्य कोऽर्थः? यः भावः सादिर्वर्तते सः निवर्तते, यस्मिन् भावत्वं सादित्वं च वर्तते तस्मिन् निवर्त्यत्वम् अपि वर्तते इति स्वीकुर्मः। इति मध्ये अवान्तरशङ्का भवितुम् अर्हति। सादित्वमात्रं निवर्त्यता प्रयोजकं न चेत् भावत्वविशिष्टसादित्वं निवर्त्यत्वे प्रयोजकं भवतु इति शङ्का। तत्र समाधानम् इदं वक्तव्यम्। एवं सति यदि भवता उच्यते भावत्वे सति सादित्वं निवर्त्यत्वे प्रयोजकं, तर्हि पुनरपि अहं पृच्छामि, प्रागभावे इदं प्रयोजकं नास्ति, तर्हि प्रागभावः कथं निवर्तते? भावत्वे सति सादित्वं निवर्त्यत्वे प्रयोजकम् इत्युक्ते तर्हि प्रागभावस्य निवृत्तिः कथं? तर्हि प्रागभावो निवर्त्यते, तत्र प्रागभावे निवर्त्यता वर्तते, तत्र निवर्त्यता प्रयोजकम् अन्यत् किञ्चित् कल्पनीयम्। सादिभावस्य निवर्त्यत्वे अन्यत् प्रयोजकं कल्पनीयम् इति कृत्वा किं जातं? प्रयोज्य प्रयोजक भावद्वयं कल्पनीयम् आपतति।
प्रयोज्य प्रयोजक भाव द्वय कल्पना प्रयुक्तं गौरवम् आगच्छति। अतः भावत्वे सति सादित्वम् इति भावस्थले एकं प्रयोजकं, प्रागभावस्य तु निवर्त्यत्वं वर्तते तत्र अन्यत् प्रयोजकम् इति किमर्थं स्वीकर्तव्यम्? एकं किंचित् निवर्त्यत्व प्रयोजकम् एकं किंचित् उपपादयितुं शक्यते चेत् स्थलद्वये वैलक्षण्येन प्रयोज्य प्रयोजक भाव द्वयं कल्पयित्वा किं साधयितुं शक्यते। तथा च इदमस्तु, किन्तु इदं प्रष्टुं शक्यते भावस्य निवृत्तिं प्रति किं प्रयोजकम् इति वक्तव्यम्। भावस्य निवृत्तिं प्रति किं प्रयोजकम्? भावत्वे सति सादित्वम्। किन्तु एवं स्वीक्रियते चेदपि अविद्यायाः अनिवर्त्यत्वं तु न आगच्छति। अविद्यायाः अनिवर्त्यत्वम् इदानीमपि उपपादयितुं न शक्यते, यतोहि अविद्यायां भावविलक्षणत्वं वर्तते इति खलु अस्माभिरुक्तं। तर्हि भवता कथमपि परिष्क्रियताम् अविद्यायाः तु निवर्त्यत्वम् आगच्छति एव इति कश्चित् विचारो वर्तते। मया क्रमेण विचारः उपपादितः। इतः परं पंक्तिशः समन्वयं कर्तुं यत्नं करिष्ये। कुत्र आरम्भः? किञ्च सादित्वम् अनादित्वं वा न निवर्त्यत्व अनिवर्त्यत्वयोः प्रयोजकम्। यथाक्रमम् अन्वयः। सादित्वं निवर्त्यत्व प्रयोजकं न, अनादित्वम् अनिवर्त्यत्वे प्रयोजकं न इति यथाक्रमम् अन्वयः कर्तव्यः। कुतः? ध्वंस प्रागभावयोः तदभावात्। ध्वंसस्य सादित्वं वर्तते, निवृत्तिर्नास्ति। प्रागभावस्य अनादित्वं वर्तते, किन्तु निवृत्तिरस्ति। तर्हि सादित्वं निवर्त्यत्वे प्रयोजकम् इति न वक्तुं शक्यते ध्वंसे व्यभिचारात्। अनादित्वम् अनिवर्त्यत्वे प्रयोजकम् इति न वक्तुं शक्यते प्रागभावे व्यभिचारात्। अयम् आशयः अनया पंक्त्या लभ्यते। किञ्च सादित्वम् अनादित्वं वा न निवर्त्यत्व अनिवर्त्यत्वयोः प्रयोजकं ध्वंस प्रागभावयोः तदभाव। मध्ये एका अवान्तर शंका। भावत्व विशिष्ट सादित्वं भवतु प्रयोजकम् इति। यत्र भावत्वे सति सादित्वं वर्तते तन्निवर्तते इति उच्यताम्। अनापि भावत्व विशेषितं तत् तथा। भावत्व विशेषितं तत् सादित्वं तथा निवर्त्यत्वे प्रयोजकम्। भावत्वे सति सादित्वं निवर्त्यत्वे प्रयोजकम् इत्यपि न। कुतः? अभावे तदसत्वेन भिन्न भिन्न प्रयोजक कल्पनापत्तेः। भोः भवता सम्यक् उक्तं भावत्वे सति सादित्वं प्रयोजकम् इति उच्यते, किन्तु प्रागभावः कथं निवर्तते इत्यत्र अन्यत् किञ्चित् प्रयोजकं वक्तव्यं स्यात्। भावस्थले निवर्त्यता प्रयोजकं किं? भावत्वे सति सादित्वम्। अभावस्य प्रागभावस्यापि निवृत्तिर्भवति, तत्र किं प्रयोजकं? तत्र अन्यत् किञ्चित् प्रयोजकम् इति भिन्न भिन्न प्रयोज्य प्रयोजक भाव कल्पना प्रयुक्तं गौरवम् आगच्छति। किञ्च पूर्वोक्तरीत्या एवं भवता उच्यते चेदपि अविद्यायां तु अनिवर्त्यत्वं नैव आगच्छति, यतोहि अविद्यायाः भाववैलक्षण्यं मया प्रागेव स्वीकृतं वर्तते इति अग्रिमया पंक्त्या उच्यते। भावनिवृत्त्यनिवृत्त्योः एव तयोः प्रयोजकत्वे च भावविलक्षण अविद्यादौ ताभ्यां तयोः अनपादानात् आपादयितुम् अशक्यत्वात्। तर्हि अस्तु, एतावत्पर्यन्त पूर्वपक्षस्य आशयः अवगतः, समाधानकर्तुः आशयः अवगतः। किन्तु निवर्त्यता प्रयोजकं किम् इति न निश्चितं खलु एतावता। किं निवर्तते किं न निवर्तते इत्यत्र कः निर्णयः वेदान्तिनाम् इत्युक्ते विवरणादौ बहुधा या रीतिः अनुसृता सा एव अत्र अनूद्यते।
नाशसामग्री वर्तते चेत् निवर्तते, नाशसामग्री न वर्तते चेत् न निवर्तते। नाशसामग्री सन्निधानं निवर्त्यत्वे प्रयोजकं, नाशसामग्री असन्निधानम् अनिवर्त्यत्वे प्रयोजकं। तत्र सादित्वं वा भावत्वं वा अनादित्वं वा इदं सर्वं न आलोचनीयं। यस्य नाशसामग्री वर्तते सः निवर्तते, यस्य नाशसामग्री न वर्तते सः न निवर्त्यते। अविद्यायाः नाशसामग्री वर्तते, विद्यारूपनाशसामग्री वर्तते, अतः तस्याः निवर्त्यत्वं वर्तते, अतः असम्भवः आपादयितुं न शक्यते इति ग्रन्थकाराः वदन्ति। तस्मात् नाशसामग्री सन्निपात असन्निपातौ एव निवर्त्यत्व अनिवर्त्यत्वयोः प्रयोजकौ इति मन्तव्यम्। नाशसामग्री सन्निपातः निवर्त्यता प्रयोजकः, नाशसामग्री असन्निपातः अनिवर्त्यत्वे प्रयोजकः इति ज्ञातव्यम्। तदपि कथं ज्ञातव्यम् इत्युक्ते फलफलकल्प्यस्वभाव एव शरणं। यद् निवर्तते तस्य नाशसामग्री वर्तते इत्याशयः, यद् न निवर्तते तस्य नाशसामग्री नास्ति इत्याशयः। तौ च फलबलकल्प्यौ इति न कोऽपि दोषः। अपि च इतः परं प्रकारान्तरेण अनुमानप्रयोगो वर्तते। पश्यन्तु, ह्यः आरभ्य अस्माभिः याः पङ्क्तयः दृश्यन्ते तत्र बहूनि अनुमानानि प्रयुक्तानि सन्ति। पङ्क्तिस्तु किञ्चित् समस्तपदघटिता वर्तते, अतः विषकलिततया पक्षसाध्यादिकम् अवगन्तुं न शक्यते इत्यस्यां स्थितौ कृपया पार्श्वे लिखित्वा स्थापयन्तु। अयम् अनुमानप्रयोगः अत्र विवक्षितः वर्तते। अग्रिमपङ्क्तौ अपि प्रकारान्तरेण पूर्वपक्षी अनुमानं करोति। पुनरपि असम्भव आपादनाय एकः अनुमानप्रयोगः पूर्वपक्षिणाम्। अविद्या अनिवर्त्या अभावविलक्षणत्वे सति अनादित्वात् आत्मवत् इति अनुमानम् अग्रे पङ्क्तौ वर्तते। अविद्या अनिवर्त्या अभावविलक्षणत्वे सति अनादित्वात् आत्मवत्। पश्यन्तु, आत्मनि अनादित्वं वर्तते, अभावविलक्षणत्वं च वर्तते। आत्मनि हेतुर्वर्तते, अभावविलक्षणत्वे सति अनादित्वम् आत्मनि वर्तते। आत्मनः अनिवर्त्यत्वम् अपि वर्तते, तर्हि तत्र साध्यम् अपि वर्तते। तथा च किं जातम्? आत्मनि मया व्याप्तिः गृहीता। यत्र अभावविलक्षणत्वे सति अनादित्वं तत्र अनिवर्त्यत्वम्। तर्हि अविद्यां पक्षीकृत्य तत्रापि अनिवर्त्यत्वं मया साध्यते। अविद्यायाः अनादित्वं श्रुतिसिद्धं वर्तते, अविद्यायाः अभावविलक्षणत्वं प्रमाणेन भवता एव उपपादयिष्यते। तर्हि अविद्यायाम् अभावविलक्षणत्वे सति अनादित्वम् इति हेतुर्वर्तते चेत् अविद्यायाः अनिवर्त्यत्वं सिद्ध्यति। तर्हि कुत्रापि अविद्यायां ज्ञाननिवर्त्यत्वं न आयाति, अतः असम्भवः इति प्रश्नकर्तुः आशयो वर्तते। अविद्या अनिवर्त्या अभावविलक्षणत्वे सति अनादित्वात् आत्मवत् इति। तत्र सिद्धान्तिना झटिति सत्प्रतिपक्षः कर्तुं शक्यते। अविद्या निवर्त्या भावविलक्षणत्वे सति अनादित्वात् प्रागभाववत्। पश्यन्तु, केवलम् अभावविलक्षणत्वं वर्तते वा? भावविलक्षणत्वम् अपि वर्तते खलु। तर्हि भावविलक्षणत्वे सति अनादित्वेन हेतुना प्रागभाववत् निवर्त्यत्वं कुतः साधयितुं न शक्यते इति झटिति प्रतिपक्षः, सत्प्रतिपक्षः। अविद्या निवर्त्या भावविलक्षणत्वे सति अनादित्वात् प्रागभाववत्। पश्यन्तु, पूर्वपक्षिणाम् अनुमानं, तत्र सत्प्रतिपक्ष उद्भावनम्, एतद्वयम् अग्रिमया पङ्क्त्या कृतम् अस्ति। अहं पङ्क्तिं पठामि, पश्यन्तु। अपि च यदि अविद्यादेः अभावविलक्षणत्व समानाधिकरण अनादित्वेन आत्मवत् अनिवर्त्यत्वं साध्यते, तर्हि भावविलक्षणत्वेन प्रागभाववत् निवर्त्यत्वमेव किं न साध्यते? नाम अनया पङ्क्त्या
अनिवर्त्यत्वं साधयितुम् इष्यते चेत् प्रागभाववत् निवर्त्यत्वं कुतो न साध्यते? प्रतिपक्षानुमानं भवति खलु इति। अस्मिन् इदानीं सत्प्रतिपक्षानुमानं वर्तते खलु, सिद्धान्तिना वेदान्तिना उक्तं सत्प्रतिपक्षानुमानम्। अविद्या निवर्त्या भावविलक्षणत्वे सति अनादित्वात् प्रागभाववत् इति सत्प्रतिपक्षानुमानं। पूर्वपक्षी अस्मिन् सत्प्रतिपक्षानुमाने व्यभिचारं शङ्कते। इदानीं व्यभिचारशङ्का स्थापनानुमाने नास्ति। सिद्धान्तिनां वेदान्तिनां सत्प्रतिपक्षानुमानं यत् वर्तते तत्र पूर्वपक्षिणा व्यभिचारः आशङ्क्यते। कुत्र व्यभिचारः इत्युक्ते अत्यन्ताभावे वा अन्योन्याभावे वा व्यभिचारो भवति। पश्यन्तु अनुमानं किम्? अविद्या निवर्त्या भावविलक्षणत्वे सति अनादित्वात् प्रागभाववत् इति अनुमानं। तत्र साध्यं निवर्त्यत्वं, हेतुः भावविलक्षणत्वे सति अनादित्वं, तर्हि अत्यन्ताभावे व्यभिचारो भवति। कथम अत्यन्ताभावे व्यभिचारः इत्युक्ते अत्यन्ताभावे साध्यं नास्ति, निवर्त्यत्वं नास्ति, तर्हि साध्याभाववति निवर्त्यत्वाभाववति अत्यन्ताभावे हेतुस्तु अस्ति, भावविलक्षणत्वं वर्तते, अनादित्वं च वर्तते। तर्हि अत्यन्ताभावे अन्योन्याभावे च साध्यं नास्ति हेतुरस्ति इति कृत्वा व्यभिचारः। यदि तु तत्र पंक्तौ किमस्ति? ध्वंस अत्यन्ताभाव अन्योन्याभावेषु व्यभिचारः इति पंक्तिरस्ति। ध्वंसे तु अनादित्वं नास्ति। तदेव ध्वंसे व्यभिचारः वक्तव्यः चेत् भावविलक्षणत्वमात्रं हेतुर्भवेत्, अन्यथा ध्वंसे व्यभिचारः स्थापयितुं न शक्यते। तर्हि भावविलक्षणत्वमात्रं यदि हेतुः तर्हि ध्वंसे व्यभिचारः, भावविलक्षणत्वे सति अनादित्वम् इति यदि हेतुः तर्हि अत्यन्ताभावे अन्योन्याभावे च व्यभिचारः इति सत्प्रतिपक्षानुमाने व्यभिचारः आशंकितः पूर्वपक्षिणा। समाधानप्रकारः पूर्वोक्तः एव। पुनरपि प्रश्नः कर्तव्यः, ध्वंसादीनाम् अधिकरणस्वरूपत्वं वर्तते वा अधिकरणातिरिक्तत्वं वर्तते वा? अधिकरणातिरिक्तत्वं वर्तते चेत् तेषां साध्यं निवर्त्यत्वमपि अस्ति। अनिवर्त्यत्वमिति केन अभिप्रायेण उच्यते? तार्किकाणां स्वमते ध्वंसस्य वा अत्यन्ताभावस्य अनिवर्त्यत्वम् अस्ति चेदपि अस्माकं मते तु यदि ब्रह्मभिन्नः सः अत्यन्ताभावः ध्वंसो वा तर्हि तस्य निवर्त्यत्वमेव वर्तते, तर्हि तत्र साध्यमपि वर्तते हेतुरपि वर्तते इति कथं व्यभिचारः? यदि तु अधिकरणस्वरूपत्वमेव स्वीक्रियते, यदि ध्वंसादीनाम् अधिकरणातिरिक्तत्वं स्वीक्रियते तर्हि तत्र साध्यम् अपि अस्ति हेतुरपि अस्ति इति कृत्वा न व्यभिचारः। यदि तु ध्वंसादीनाम् अधिकरणस्वरूपत्वं ब्रह्मरूपत्वं स्वीक्रियते तर्हि तत्र साध्यमपि नास्ति हेतुरपि नास्ति इति कृत्वा न व्यभिचारः। इदानीं ध्वंसादीनाम् अधिकरणरूपत्वम् इत्युक्ते ब्रह्मरूपत्वं स्वीकर्तव्यं, तर्हि तत्र भावविलक्षणत्वमपि न आयाति, हेतुरपि नास्ति साध्यमपि नास्ति। उभयथापि व्यभिचारः सत्प्रतिपक्षानुमाने न भवति इति समाधानकर्तुः आशयः। पश्यन्तु, मिलित्वा पुनरपि पंक्तिं पठामि। अपि च यदि अविद्यादेः अभावविलक्षणत्व समानाधिकरण अनादित्वेन आत्मवत् अनिवर्त्यत्वं साध्यते तर्हि भावविलक्षणत्वेन प्रागभाववन् निवर्त्यत्वमेव किं न साध्यते? न च ध्वंस अत्यंत अन्योन्याभावेषु व्यभिचारः अधिकरणातिरेके तेषामपि निवर्त्यत्वाभ्युपगमात् इति। अत्र स्मर्तव्यः अंशः एतावानेव। ध्वंसे व्यभिचारः वक्तव्यः चेत् भावविलक्षणत्वमात्रं हेतुर्भवेत्। यदि भावविलक्षणत्वे सति अनादित्वम् इति हेतुः अस्ति तर्हि अत्यन्ताभावे व्यभिचारो भवति इति अत्र स्मर्तव्यः अंशः जातम्। अनुमानप्रयोगाः सर्वेपि समाप्ताः। इतः परं प्रकारान्तरेण कश्चित् प्रश्नो वर्तते। वस्तुतः इतः परं यः प्रश्नः सः अत्यन्तम् अशुद्धः एव वर्तते, भ्रान्त्या पृष्टः इति भाति। किमस्ति इत्युक्ते प्रश्नकर्तुः कः आशयः इति ज्ञातव्यम्।
किं जातं प्रातिभासिकस्य ज्ञातैकसत्ताकत्वं वर्तते। प्रातिभासिकं वस्तु कदा अपि अज्ञातं नैव तिष्ठति। तर्हि यावत्पर्यन्तं प्रातिभासिकस्य ज्ञानं वर्तते तावत्पर्यन्तं प्रातिभासिकम् अपि वर्तते। यावत्पर्यन्तं मिथ्याभूतस्य ज्ञानं वर्तते तावत्पर्यन्तं मिथ्याभूतं वस्तु अपि वर्तते इति तु वेदान्तिनां प्रक्रियायां सिद्धमेव। किन्तु पूर्वपक्षी इदानीं विपरीतम् आपादयति। तर्हि यावत्पर्यन्तं वस्तु वर्तते तावत्पर्यन्तं तद् ज्ञानमपि वर्तते इति उक्तं खलु। तर्हि अहं किं करोमि, यावत्पर्यन्तं ज्ञानं वर्तते तावत्पर्यन्तं वस्तु वर्तते इति स्वीकरोमि। यावत्पर्यन्तम् अविद्यायाः ज्ञानं वर्तते तावत्पर्यन्तम् अविद्या वर्तते इति स्वीक्रियताम्। यावत्पर्यन्तं सुखं वर्तते, यावत्पर्यन्तं सुखज्ञानं वर्तते तावत्पर्यन्तं सुखं वर्तते खलु। यावत्पर्यन्तं शुक्तिरूप्यज्ञानं वर्तते तावत्पर्यन्तं शुक्तिरूप्यं वर्तते खलु। तर्हि यावत्पर्यन्तम् अज्ञानज्ञानं वर्तते तावत्पर्यन्तम् अज्ञानमपि वर्तते। इदानीम् अज्ञानज्ञानम् इत्युक्ते साक्षिरूपं ज्ञानं। साक्षिरूपं ज्ञानं सर्वदा वर्तते। तर्हि अज्ञानम् अपि सर्वदा वर्तेत। अज्ञानस्य अनिवर्त्यत्वं नास्ति इति प्रकारान्तरेण प्रश्नः क्रियते। पश्यन्तु किं जातमिति स्मरन्तु। साक्षी सर्वदा वर्तते इति कृत्वा साक्षिभास्या अविद्या सर्वदा वर्तते इति एतैरुच्यते। किन्तु अत्र भ्रान्तिः अस्ति। साक्षी इदानीं शुक्तिरूप्यस्य भासकोऽपि साक्षी, सुखादीनां भासकोऽपि साक्षी, किन्तु यावत्पर्यन्तं साक्षी वर्तते तावत्पर्यन्तं शुक्तिरूप्यं वर्तते इति अङ्गीक्रियते वा? यावत्पर्यन्तं साक्षी वर्तते तावत्पर्यन्तं सुखं वर्तते इति अङ्गीक्रियते वा? नैव तथा अङ्गीक्रियते। अतः तद्भ्रान्त्या प्रश्नः कृतः इत्येव भाति। प्रक्रियाम् अज्ञात्वा वस्तुतः यावत्पर्यन्तं सुखं वर्तते तावत्पर्यन्तं सुखभानं वर्तते इति वक्तव्यं, न तु यावत्पर्यन्तं साक्षिरूपं भानं वर्तते तावत्पर्यन्तं सुखं वर्तते। तथा कोऽपि नियमः नैव उक्तः वेदान्तिना। किन्तु एतादृशः प्रश्नः कृतः अस्ति। प्रश्नकर्तुः आशयः कः इति ज्ञातव्यं। यावत् स्वविषयकज्ञानसत्त्वं तावत् स्वसत्त्वम् इति नियमम् अभ्युपगम्य अयं प्रश्नः। यावत् स्वविषयकज्ञानसत्त्वं तावत्पर्यन्तं स्वसत्त्वम् इति नियमम् अभ्युपगम्य यावत् स्वपदेन अविद्या गृह्यतां, यावत्पर्यन्तम् अविद्याविषयकं ज्ञानं किं तज्ज्ञानं? साक्षिरूपं ज्ञानं। यावत्पर्यन्तम् अविद्याविषयकं साक्षिरूपं ज्ञानं तावत्पर्यन्तम् अविद्यायाः सत्त्वम् इत्युक्ते साक्षी कियत्पर्यन्तं वर्तते? साक्षी सर्वदा वर्तते। तर्हि कदापि अविद्यायाः निवृत्तिः न स्यात् इति पूर्वपक्षिणा आपादितं। समाधानं सरलम्। अयं नियमः नास्ति। कुतो नास्ति इत्युक्ते शुक्तिरूप्यज्ञानमपि साक्षिरूपम् एव, सुखज्ञानम् अपि साक्षिरूपम् एव, किन्तु यावत्पर्यन्तं साक्षी तिष्ठति तावत्पर्यन्तं शुक्तिरूप्यं तिष्ठति इति अस्ति वा? यावत्पर्यन्तं साक्षी तिष्ठति तावत्पर्यन्तं सुखं तिष्ठति इति अस्ति वा? नास्ति। तर्हि यावत्पर्यन्तं साक्षी तिष्ठति तावत्पर्यन्तम् अविद्यापि तिष्ठेत्, अविद्यायाः निवृत्तिर्न स्यादिति कीदृशम् आपादनमिदम् इति आशयेन समाधानं वर्तते। पश्यन्तु, पङ्क्तिं पठामि। न च अज्ञानस्य यावत् स्वविषयधीरूपसाक्षिसत्त्वम् अनुवृत्तिनियमेन निवृत्त्ययोगः। अज्ञानस्य निवृत्त्ययोगः कुतः? साक्षी अनुवर्तते इति कृत्वा। यावत्पर्यन्तं स्वविषयकं ज्ञानं वर्तते तावत्पर्यन्तं स्वसत्त्वं वर्तते। यावत् स्वविषयधीरूपसाक्षिसत्त्वम् अनुवर्तते तावत्पर्यन्तं स्वसत्त्वम् अपि अनुवर्तते। तर्हि अविद्यायाः निवृत्तिः न युज्यते इति प्रश्नकर्तुः आशयः। अज्ञानस्य
यावत् स्वविषयधीरूपसाक्षिसत्त्वम् साक्षिसत्त्वम् अनुवृत्तिनियमेन निवृत्त्ययो अज्ञानस्य निवृत्त्ययोगः इति न च वाच्यम्। कुतः न च वाच्यम्? भोः अन्यत्र पश्यन्तु कीदृशी स्थितिः। दुःखशुक्तिरूप्यादेः स्वभासके साक्षिणि सत्येव निवृत्त्यभ्युपगमात्। भोः सुखमपि साक्षिभास्यं, दुःखमपि साक्षिभास्यं, शुक्तिरूप्यम् अपि साक्षिभास्यं, किन्तु साक्षी वर्तते तदानीमेव तेषां निवृत्तिर्भवति न वा? तर्हि साक्षी अनुवर्तते चेत् अस्य निवृत्तिर्न भवेत् इति कथम् आपादयितुं शक्यते? तादृशः कोऽपि नियमो नास्ति। दुःखशुक्तिरूप्यादेः स्वभासके साक्षिणि सत्येव निवृत्त्यभ्युपगमेन किं सिद्धं? साक्षिभास्यानां यावत् साक्षिसत्त्वम् अवस्थान नियम अनभ्युपगमात् एतादृशः नियमः नाङ्गीकर्तुं शक्यते। यावत् पर्यन्तं साक्षी तिष्ठति तावत् पर्यन्तं साक्षिभास्यम् अपि तिष्ठति इति नियमो नास्ति इति जातम्। अस्यैव प्रश्नस्य तुष्यतु दुर्जनन्यायेन प्रकारान्तरेण समाधानम्। एतावत् पर्यन्तं यावत् पर्यन्तं साक्षी तिष्ठति तावत् पर्यन्तं साक्षिभास्यम् अपि अनुवर्तते इति नियमः नाङ्गीक्रियते इति उक्तम्। इतः परम् अस्तु वा अयं नियमः, तथापि अविद्यायाः निवृत्तिः उपपादयितुं शक्यते इति अग्रिमः ग्रन्थः तुष्यतु दुर्जनन्यायेन। किमित्युक्ते साक्षिणः अपि अस्थिरत्वं ब्रूमः इति। साक्षी सर्वदा वर्तते इति मास्तु। तर्हि एतावत् पर्यन्तं किम् उक्तं? साक्षी अनुवर्तते चेदपि साक्षिभास्यम् अनुवर्तेत इति नियमो नास्ति, सुखदुःखादिषु व्यभिचारात् इति उक्तम्। इतः परं प्रकारान्तरेण समाधानं। साक्षी अपि नानुवर्तते इति उच्यते, तर्हि कोऽपि क्लेशो नास्ति इति पश्यन्तु। किञ्च केवलचिन्मात्रं न साक्षी किन्तु अविद्यावृत्त्युपहितम्। इदमेव ह्यः मया आदौ उक्तम्। अस्मिन्नपि प्रकरणे इदं पुनरपि सिद्धिकारैरुच्यते। केवलम् अविद्योपहितं चैतन्यं साक्षी इति न, अविद्यावृत्त्युपहितचैतन्यं साक्षी इति तैरुक्तम् अस्ति। किञ्च केवलचिन्मात्रं न साक्षी किन्तु अविद्यावृत्त्युपहितम्। अविद्यावृत्तेः उपाधेः अस्थिरत्वं वर्तते चेत् साक्षिणः अपि अस्थिरत्वं वर्तते इति अग्रिमपङ्क्तौ। तथा च अस्थिर अविद्यावृत्त्युपहितस्य साक्षिणोऽप्यस्थिरत्वेन तच्छत्वपर्यन्तम् अवस्थाने अपि अविद्यादेर्निवृत्तिस्तु उपपद्यते। साक्षी अपि निवर्तते, अविद्या अपि निवर्तते। तर्हि जातं साक्षिणः अपि अस्थिरत्वं कुतः? उपाधेः अस्थिरत्वात्। उपाधिः कः? अविद्यावृत्तिः उपाधिः। अविद्यावृत्तिस्तु क्षणिका, सा अस्थिरा। तर्हि अविद्यावृत्त्युपहितस्य साक्षिणः अपि अस्थिरत्वं वर्तते। तर्हि यावत् पर्यन्तं साक्षी अनुवर्तते तावत् पर्यन्तं साक्षिभास्यमपि अनुवर्तते इति नियमः स्वीक्रियताम्। साक्षी एव सर्वदा नानुवर्तते, तर्हि अविद्या अपि सर्वदा नानुवर्तते। अविद्यायाः निवृत्तिः उपपादयितुं शक्यते एव इति अस्याः पङ्क्तेः आशयः वर्तते। किञ्च आचार्य दुख शुक्ति रूप्यादेः स्वभासके साक्षिणे यावत् साक्षी सत्वम् अवस्थान्यम् अनभ्युपगमात्। अत्र साक्षी पदस्य परिभाषा का अस्ति? तदेव इदानीम् अविद्योपहितम् इत्येव वक्तव्यं खलु। अविद्योपहितं चेत् अन्यथा पङ्क्तिः न युज्यते। यदि अत्रापि वृत्त्युपहितम् इति उच्यते तत्र साक्षी अस्थिरः एव भविष्यति। तर्हि किञ्च केवल चिन्मात्रं न साक्षी। केवलचिन्मात्रं तु साक्षी इति कुत्रापि न उक्तमेव। अविद्योपहितं वा अविद्यावृत्त्युपहितं वा इत्येव। किन्तु अविद्या प्रतिबिम्बित तत्तु तत्र पश्यन्तु अहं वदामि। तत्र तत् प्रतीत्युपपत्तिः इति प्रकरणमस्ति खलु। तत्र सा पङ्क्तिः वर्तते अविद्यावृत्तिप्रतिबिम्बितचैतन्यं साक्षी इति। किन्तु तत्र अस्माकं पाठे एवम् उक्तमासीत् अविद्यावृत्तिप्रतिबिम्बितचैतन्यं साक्षी इत्युक्ते भामती मतरीत्या योजयितुं न शक्यते इति कृत्वा प्रतिबिम्बितचैतन्यमिति केवलं विवरणमतरीत्या एव योजयितुं शक्यते। किन्तु अविद्यावृत्त्युपहितम् इत्युक्ते विवरणेऽपि तद्युज्यते।
भामतीकाररीत्यापि युज्यते इति तत्र आचार्यैः पाठितमासीत्। तन्मया दृष्ट्वा स्थापितं। तत्र तथैव अस्ति, प्रतिबिम्बितपदम् अस्ति, किन्तु तत् प्रतिबिम्बवादे एव युज्यते। भामतीकाराणां मते पुनः प्रकारान्तरेण निरूपणस्य अपेक्षा स्यात्। अतः प्रतिबिम्बितचैतन्य इति कथनापेक्षया उपहितचैतन्यम् इति उच्यते चेत् सम्यक् भवति इति अस्माकं पाठे तथा चिन्तितमासीत्। अतः अविद्यावृत्त्युपहितचैतन्यम् अविद्यावृत्तिप्रतिबिम्बितम् इत्यस्य महान् भेदो नास्ति, प्रक्रियाभेदः एव केवलम्। अत्र आचार्य अविद्यावृत्ति उपहितं चैतन्यं यदा वयं ब्रूमः तदा उपहित चैतन्ये अविद्यावृत्त्याः प्रवेशो नास्ति न भवति उपहितत्वात्। कदापि। हा, सो तदा उपहित चैतन्यं कथम् अस्थिरं भवति? उपहित चैतन्यम् अस्थिरं न भवेत्। यदि प्रतिबिम्बितं स्यात् तर्हि अविद्यायाः अविद्यावृत्तेः अस्थिरत्वं वर्तते, तर्हि उपाधेः अस्थिरत्वं वर्तते चेत् उपहितम् अस्थिरम् इति न वा? घटावच्छिन्नम् आकाशम् इति मया यदा व्यवह्रियते, कियत्पर्यन्तं व्यवहर्तुं शक्यते? यावत्पर्यन्तं घटो वर्तते तावत्पर्यन्तमेव घटावच्छिन्नम् आकाशं वर्तते। घटो नास्ति चेत् तद् घटावच्छिन्नं न भवति, तद् महाकाश इति पदेनैव व्यपदेष्टव्यम्। उपहितचैतन्यम् इति कियत्पर्यन्तं वक्तुं शक्यते? यावत्पर्यन्तम् उपाधिर्वर्तते तावत्पर्यन्तं। पश्यन्तु किम् उक्तम्, उपाधेः ज्ञानविषयत्वं नास्ति, स्वरूपेण तु उपयुज्यते इति उक्तं खलु। उपाधिस्तु किं वृत्त्युपरागः सत्तया उपयुज्यते, न तु भास्यतया विषयकोटिप्रवेशेन। अस्य कोऽर्थः? उपाधेः ज्ञानविषयत्वं नास्ति, किन्तु स्वरूपसत्ता वर्तते एव। तर्हि यावत्पर्यन्तम् उपाधिर्वर्तते तावत्पर्यन्तमेव उपहितं वर्तते। उपाधिर्नास्ति चेत् उपहितं नास्ति इत्येव आशयः, तत् शुद्धं भविष्यति। भविष्यति इत्युक्ते अस्माभिः व्यवहर्तुं शक्यते। वस्तुतः किमपि न जातम्, इदानीं घटः उत्पन्नः, घटावच्छिन्नम् आकाशम् इति अस्माभिः व्यवह्रियते। घटेन किमपि कृतं, घटेन आकाशस्य अवच्छेदः कृतः इति न आशयः। घटेन किं कृतं? किमपि न कृतम्। आकाशस्य किमपि जातं वा? आकाशस्यापि किमपि न जातम्। अस्माकं तत्र व्यवहारो जातः केवलम्, अयं घटावच्छिन्नाकाशः। घटेन किमपि न कृतं, न वा आकाशस्य किमपि जातम्। अस्माभिः इतः परं व्यवहर्तुं शक्यते। यावत्पर्यन्तं घटो वर्तते तावत्पर्यन्तम् अस्माभिः व्यवहर्तुं शक्यते अयं घटाकाशः इति। घटो नास्ति चेत् व्यवहर्तुमपि न शक्यते घटाकाशः इति। अस्माकं भ्रमः। इदानीम् अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति उच्यते चेत् अन्तःकरणम् आगत्य चैतन्यस्य अवच्छेदं करोति, तदानीं सः जीवो भवति इति प्रक्रिया नास्ति। अस्माकं तथा भ्रमः, अहम् अन्तःकरणावच्छिन्नः अस्मि इति अस्माकं भ्रमः। अयं भ्रमः अपेक्षितः, तदानीमेव व्यवहर्तुं शक्यते। अहम् अनवच्छिन्नं चैतन्यमिति अस्ति चेत् मुक्तः खलु सः। एतादृशं भ्रमम् अभ्युपगम्यैव सर्वापि प्रक्रिया वक्तव्या इति स्थितिः। तद्वत् प्रकृते अविद्यावृत्तिः अस्थिरा चेत् अविद्यावृत्त्युपहितं चैतन्यमपि अस्थिरमिति वक्तुं शक्यते। तत्र विशेष्यांशः अस्थिरः इति न अभिप्रायः। किन्तु यदि उपाधिर्नास्ति तर्हि तद् उपहितमपि न भवति, तदानीं तत् शुद्धं भवति। शुद्धं चैतन्यं साक्षी न इति अत्रैव उक्तं खलु। केवलचिन्मात्रं न साक्षी, अयं तत्र अभिप्रायो वर्तते। किञ्च केवलचिन्मात्रं न साक्षी किन्तु अविद्यावृत्त्युपहितं, तथा च अस्थिर अविद्यावृत्त्युपहितस्य साक्षिणः अपि अस्थिरत्वेन तत्सत्त्वपर्यन्तम् अवस्थाने अपि अविद्यादेर्निवृत्तिरुपपद्यते इति जातं। तादृशी एव शङ्का अग्रिमपङ्क्तौ वर्तते। पश्यन्तु, रूप्याकारवृत्तिः यदा नास्ति तदानीं रूप्यमपि नास्ति। एवमेव अविद्यावृत्तिर्नास्ति चेत् अविद्यापि न भवेत् इति एकः प्रश्नः। इदं किम् इत्युक्ते जातिः इति उच्यते। किञ्चित् साधर्म्यं दृष्ट्वा कश्चित् प्रश्नः क्रियते। साधर्म्यसमाजातिः वैधर्म्यसमाजातिः इति जातेः बहुधा विभागः कृतः। तादृशः प्रश्नः अस्ति अयम्। शुक्तिरूप्यवृत्तिः यदा नास्ति तदानीं शुक्तिरूप्यमस्ति वा? नास्ति। तर्हि अविद्यावृत्तिर्यदा नास्ति तदानीम् अविद्यापि न भवेत्।
अविद्यावृत्तिः कदा नास्ति? सुषुप्त्यादौ नास्ति। तर्हि तत्र अविद्यापि न भवेत् इति प्रश्नकर्तुः आशयः। समाधानम् अस्माभिः वक्तव्यम्। केन अभिप्रायेण प्रश्नः कृतः इत्यपि ज्ञातव्यं, तदर्थं मया उक्तम्। रूप्यवृत्तिर्नास्ति चेत् रूप्यमपि नास्ति इति वेदान्तिना स्वीक्रियते खलु? स्वीक्रियते। तर्हि अविद्यावृत्तिः यदा नास्ति तदानीम् अविद्यापि न भवेत्। अविद्यावृत्तिः कदा नास्ति इत्युक्ते सुषुप्तौ नास्ति, तर्हि तत्र अविद्या न भवेत् इति आशयः प्रश्नकर्तुः। पश्यन्तु, न च वृत्त्यनुपधानदशायाम् अविद्यादेः शुक्तिरूप्यवत् असत्त्वापत्तिः। शुक्तिरूप्यविषयिणी वृत्तिर्यदा नास्ति तदा शुक्तिरपि नास्ति इति यथा स्वीकृतं, तद्वत् अविद्यावृत्तिः यदा नास्ति तदानीम् अविद्यायाः अपि सत्त्वं न स्यात् किल इति आक्षेप्तुः आशयः। समाधानं किं? सादिपदार्थे एव तादृङ्नियमात्। भोः, अयं नियमः सादिपदार्थे एव वर्तते। इदमेकं समाधानं। द्वितीयं समाधानं, मुख्यं समाधानं केन उक्तं? तत्र सुषुप्तौ अविद्यावृत्तिर्नास्ति इति। सुषुप्तौ अविद्यावृत्तिरङ्गीक्रियते। न किञ्चिदवेदिशम् इति उत्थाय स्मरति न वा? तर्हि अवश्यं तत्र अविद्यावृत्तिरासीत् इति वस्तुतस्तु समाधानम् अस्ति। किं? धारावाहिक अविद्यावृत्तिपरम्परायाः अतिसूक्ष्मायाः अभ्युपगमाच्च नास्ति इति किमर्थं? सुषुप्तौ अपि अविद्यावृत्तिर्वर्तते। सूक्ष्मा अविद्यावृत्तिपरम्परा सर्वदा वर्तते। अनुव्यवसायात्मकं ज्ञानं नास्ति इत्युक्ते तत्र कोऽपि क्लेशो नास्ति। यद् ज्ञायते तत्सर्वं पुनः अनुव्यवसायेनापि विषयीकर्तव्यमिति नियमो नास्ति, किन्तु स्मरणं सर्वम् अनुभवपूर्वकम्। उत्थाय स्मरति न किञ्चिदवेदिशं, तर्हि अवश्यम् अविद्यावृत्तिः सुषुप्तौ आसीत्। धारावाहिक अविद्यावृत्तिपरम्परायाः अतिसूक्ष्मायाः अनभ्युपगमाच्च इति शिवम् इति प्रथमलक्षणस्य विचारः सर्वांशेन जातः वर्तते। भावत्वे सति अनादिभावत्वे सति ज्ञाननिवर्त्यत्वम् इति लक्षणं। तत्र क्रमेण अव्याप्तिः अतिव्याप्तिः असम्भवश्च आक्षिप्तः। तस्य सर्वस्यापि समाधानम् उक्तं। मध्ये एकेन वाक्येन ज्ञानत्वेन ज्ञाननिवर्त्यत्वम् इति तु लक्षणान्तरम् इत्यपि उक्तम्। इतः परं तृतीयं लक्षणम् आरभ्यते, यद्वा भ्रमोपादानत्वम् अज्ञानलक्षणम् इति तृतीयं लक्षणम्। आचार्य, सुषुप्तौ यत् अविद्यावृत्तिः अस्ति तस्य त्रयात्मका रूपं वर्ण्यते। साक्षी आकारा अविद्यावृत्तिः, सुखाकारा अविद्यावृत्तिः, अज्ञानाकारा अविद्यावृत्तिः। तत्र साक्षी आकारा अविद्यावृत्तिः अभ्युपगम्य मम महान् क्लेशः अस्ति कि कथं साक्षी आकारा अविद्यावृत्तिः अभ्युपगम्यते सुषुप्तौ। इदं कुत्र अस्ति? कस्मिन् प्रकरणे अस्ति? इसमें अज्ञानवादे प्रत्यक्ष प्रमाणे। हाँ, द्रष्टव्यं, दीर्घं प्रकरणं। मम प्रश्नः मतलब मूल कारणं यत् अस्ति यत् सुषुप्तौ वयं साक्षी आकारा अविद्यावृत्तिः अभ्युपगम्यते, तत्र जागृति अपि अस्माभिः तत् स्वीक्रियते वा? अहं दृष्ट्वा वदामि, अदृष्ट्वा अस्य प्रश्नस्य उत्तरं वक्तुं न शक्यते। इदानीं तृतीयं लक्षणं, यद्वा भ्रमोपादानत्वम् अज्ञानलक्षणम्। इदमत्र ज्ञातव्यमस्ति। साक्षात् श्रुत्वैव ब्रह्मणि अतिव्याप्तिः इति भाति खलु। ब्रह्मणः अपि सकलजगदुपादानत्वम् अस्ति, तर्हि भ्रमोपादानत्वम् अपि अस्ति। तर्हि ब्रह्मणि एव अतिव्याप्तिः स्यात् किल इत्युक्ते तदर्थम् एव अग्रिमः ग्रन्थः कस्मिन् पक्षे इदं लक्षणम् इति सम्यक् ज्ञातव्यम्। तत्र मायायाः जगदुपादानत्वं वा ब्रह्मणः जगदुपादानत्वं वा उभयोः जगदुपादानत्वं वा इति विचारः सिद्धान्तलेशसङ्ग्रहस्य प्रथमपरिच्छेदे आदौ एव विधिविचारं समाप्य स एव विचारो वर्तते। तत्र प्रायः 5
मतानि निर्दिष्टानि सन्ति तत्र सिद्धान्तमुक्तावलीकारैः इदमुक्तं मायाशक्तिरेव उपादानं न ब्रह्म ब्रह्मणि उपादानत्वव्यवहारः गौणः इति तन्मतानुसारेण भ्रमोपादानत्वम् अज्ञानस्य लक्षणम् अन्यथा ब्रह्मणः उपादानत्वं यैः स्वीक्रियते तन्मते तु अतिव्याप्तिरेव भविष्यति ब्रह्मणि अतिव्याप्तम् इति स्यात् अतः मायाशक्तिरेव उपादानं न ब्रह्म ब्रह्म तु नाम ब्रह्मणि उपादानत्वपदं गौणम् इति सिद्धान्तमुक्तावलीकारैरुक्तं तन्मतम् आश्रित्य इदं लक्षणं योजनीयम् ब्रह्मैव उपादानं मायाद्वारकारणम् इति संक्षेपशारीरक आचार्याणां मतम् ब्रह्मैव उपादानं माया सहकारिकारणम् इति भामतीकाराणां मतम् अस्मिन् पक्षे इदं योजयितुं न शक्यते अनन्तरम् एकं मतमस्ति पदार्थतत्त्वनिर्णयकाराणां ब्रह्म माया इति उभयम् उपादानम् इत्यपि एकं मतमस्ति तस्मिन् मते ब्रह्मणि अतिव्याप्तिः भवेत् खलु इत्युक्ते तर्हि तत्र एकं विशेषणम् अपेक्षितम् अचेतनत्वे सति भ्रमोपादानत्वम् इति लक्षणम् उच्यते चेत् कोऽपि दोषः न आयाति अयं विचारः तत्र आदौ कासुचित् पङ्क्तिषु वर्तते लक्षणं निर्दिश्य इदं लक्षणं कस्मिन् पक्षे योजनीयम् इति चर्चा पश्यन्तु यद्वा भ्रमोपादानत्वम् अज्ञानलक्षणम् इदञ्च लक्षणं विश्वभ्रमोपादानमायाधिष्ठानं ब्रह्म इति पक्षे इत्युक्ते भ्रमोपादानं या माया तस्याः मायायाः अधिष्ठानं ब्रह्म ब्रह्म साक्षात् भ्रमोपादानं न भ्रमोपादानत्वं मायायाः एव मायायास्तु अधिष्ठानं भवति ब्रह्म इति यत् मतं वर्तते तन्मतम् अभ्युपगम्यैव इदं लक्षणं योजनीयम् इदञ्च लक्षणं विश्वभ्रमोपादानमायाधिष्ठानं ब्रह्म इति पक्षे कस्मिन् पक्षे न तु ब्रह्ममात्रोपादानत्वपक्षे ब्रह्ममात्रोपादानत्वपक्षः इत्युक्ते संक्षेपशारीरकाचार्याणां भामतीकाराणां च तेषां मते मायायाः द्वारकारणत्वं वा सहकारिकारणत्वं वा वर्तते तस्मिन् पक्षे इदं लक्षणं न योजनीयम् कस्मिन् पक्षे इतोपि न योजनीयं ब्रह्मसहित अविद्योपादानत्वपक्षे वा तस्मिन्नपि पक्षे न योजनीयम् अतः ब्रह्मणि न अतिव्याप्तिः इतरत्र तु पक्षे यदि ब्रह्मसहित अविद्योपादानत्वपक्षः अङ्गीक्रियते तर्हि किञ्चित् अचेतनत्वे सति इति वा परिणामित्वे सति इति वा विशेषणं योजनीयम् इतरत्र तु पक्षे परिणामित्वेन अचेतनत्वेन वा भ्रमोपादानं विशेषणीयम् इति न दोषः अत्र फुल स्टॉप अपेक्षितम् अस्माकं पुस्तके नास्ति भवतां पुस्तके नास्ति चेत् कृपया अत्र फुल स्टॉप कुर्वन्तु एतदुपरि न्यायामृतकारैः केचन प्रश्नाः कृताः वस्तुतः इमे प्रश्नाः पूर्वोक्तशैल्या एव वर्तन्ते अभावं प्रति कथम् अस्य अज्ञानस्य उपादानत्वं स्यात् इति रूपेण प्रश्नाः सन्ति तर्हि उपादानत्वे किं प्रयोजकम् उपादेयत्वे किं प्रयोजकम् इति विचारो वर्तते तं विचारं श्वः पश्यामः वयम् अद्य तु समापनीयं यदि प्रश्नाः सन्ति तर्हि पृच्छन्तु अन्यथा किञ्चित् कण्ठे एव कण्ठः न सहकरोति इति भाति प्रश्नाः न सन्ति चेत् श्वः पश्यामः अस्तु समापयामः मायाकल्पितमातृता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः।
स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते